नमो भगवते वासुदेवाय। अथ 63तमोऽध्यायः। श्रीशुक उवाच अपश्यतां चानिरुद्धं तद्बन्धूनां च भारत। चत्वारो वार्षिका मासा व्यतीयुरनुशोचतां। नारदात् तदुपाकर्ण्य वार्तां बद्धस्य कर्म च। प्रययुः शोणितपुरं वृष्णयः कृष्णदेवताः। प्रद्युम्नो युयुधानश्च गदः साम्बोऽथ सारणः। नन्दोपनन्दभद्राद्या रामकृष्णानुवर्तिनः। अक्षौहिणीभिर्द्वादशभिः समेताः सर्वतो दिशं। रुरुधुर्बाणनगरं समन्तात् सात्वतर्षभाः। भज्यमानपुरोद्यान प्राकाराट्टालगोपुरं। प्रेक्ष्यमाणो रुषाविष्टस्तुल्यसैन्योऽभिनिर्ययौ। बाणार्थे भगवान् रुद्रः ससुतैः प्रमथैर्वृतः। आरुह्य नन्दिवृषभं युयुधे रामकृष्णयोः। आसीत् सुतुमुलं युद्धमद्भुतं रोमहर्षणं। कृष्णशङ्करयोराजन् प्रद्युम्नगुहयोरपि। कुम्भाण्डकूपकर्णाभ्यां बलेन सह संयुगः। साम्बस्य बाणपुत्रेण बाणेन सह सात्यकेः। ब्रह्मादयः सुराधीशा मुनयः सिद्धचारणाः। गन्धर्वाप्सरसो यक्षा विमानैर्द्रष्टुमागमन्। शङ्करानुचराञ्छौरिर्भूतप्रमथगुह्यकान्। डाकिनीर्यातुधानांश्च वेतालान् सविनायकान्। प्रेतमातृपिशाचांश्च कूष्माण्डान् ब्रह्मराक्षसान्। द्रावयामास तीक्ष्णाग्रैः शरैः सार्ङ्गधनुश्च्युतैः। पृथग्विधानि प्रायुङ्क्त पिनाक्यस्त्राणि सार्ङ्गिणे। प्रत्यस्त्रैः शमयामास सार्ङ्गपाणिरविस्मितः। ब्रह्मास्त्रस्य च ब्रह्मास्त्रं वायव्यस्य च पार्वतम्। आग्नेयस्य च पार्जन्यं नैजं पाशुपतस्य च। मोहयित्वा तु गिरिशं जृम्भणास्त्रेण जृम्भितं। बाणस्य पृतनां शौरिर्जघानासिगदेषुभिः। स्कन्दः प्रद्युम्नबाणौघैरर्द्यमानः समन्ततः। असृग्विमुञ्चन् गात्रेभ्यः शिखिनापाक्रमदरणात्। कुम्भाण्डः कूपकर्णश्च पेततुर्मुसलार्दितौ। दुद्रुवुस्तदनीकानि हतनाथानि सर्वतः। विशीर्यमाणं स्वबलं दृष्ट्वा बाणोऽत्यमर्षणः। कृष्णमभ्यद्रवत्सङ्ख्ये रथी हित्वैव सात्यकीं। धनूंस्याकृष्य युगपद बाणः पञ्चशतानि वै। एकैकस्मिञ्छरौ द्वौ द्वौ सन्दधे रणदुर्मदः। तानि चिच्छेद भगवान् धनूंषि युगपद्धरिः। सारथिं रथमश्वांश्च हत्वा शङ्खमपूरयत्। तन्माता कोटरा नाम नग्ना मुक्तशिरोरुहा। पुरोवतस्थे कृष्णस्य पुत्रप्राणरिरक्षया। ततस्तिर्यं मुखो नग्ना मनिरीक्षन् गदाग्रजः। बाणश्च तावद्विरथश्छिन्नधन्वाभिसत्पुरं। विद्राविते भूतगणे
ज्वरस्तु त्रिशिरास्त्रिपात् अभ्यधावतदासारहं दहन्निव दिशो दश। अथ नारायणो देवस्तं दृष्ट्वा व्यसृजज्वरं माहेश्वरो वैष्णवश्च युयुधाते ज्वराबुभौ। माहेश्वरः समाक्रन्दन् वैष्णवेन बलार्दितः अलब्ध्वा भयमन्यत्र भीतो माहेश्वरो ज्वरः। शरणार्थी हृषीकेशं तुष्टावप्रयताञ्जलिः ज्वर उवाच नमामि त्वानन्तशक्तिं परेशं सर्वात्मानं केवलं ज्ञप्तिमात्रं विश्वोत्पत्तिस्थानसंरोधहेतुं यत्तद्ब्रह्म ब्रह्मलिङ्गं प्रशान्तं कालो दैवं कर्म जीवः स्वभावो द्रव्यं क्षेत्रं प्राण आत्मा विकारः तत्संघातो बीजरोह प्रवाहस्त्वन्मायैषा तन्निषेधं प्रपद्ये नानाभावैर्लीलयैवोपपन्नैर्देवान् साधून् लोकसेतून् बिभर्षि अंस्युन्मार्गान् हिंसया वर्तमानान् जन्मैतत्ते भारहाराय भूमेः तप्तोऽहं ते तेजसा दुस्सहेन शान्तोग्रेणात्युल्बणेन ज्वरेण तावत्तापो देहिनां तेऽङ्घ्रिमूलं नो सेवेरन्यावदासानुबद्धाः। श्रीभगवानुवाच त्रिशिरस्ते प्रसन्नोऽस्मि वेतु ते मज्ज्वराद्भयं यो नौ स्मरति संवादं तस्य त्वन्न भवेद्भयम् इत्युक्तोच्युतमानम्य गतो माहेश्वरो ज्वरः बाणस्तु रथमारूढः प्रागाद्योत्स्यञ्जनार्दनं ततो बाहुसहस्रेण नानायुधधरोऽसुरः मुमोच परमक्रुद्धो बाणांश्चक्रायुधे नृप तस्यास्यतोस्त्राण्यसकृत् चक्रेण क्षुरनेमिना चिच्छेद भगवान् बाहून् शाखा इव वनस्पतेः बाहुषुच्छिद्यमानेषु बाणस्य भगवान् भवः भक्तानुकम्प्युपव्रज्य चक्रायुधमभाषत। श्रीरुद्र उवाच त्वं हि ब्रह्म परं ज्योतिर्गूढं ब्रह्मणि वाङ्मये यं पश्यन्त्यमलात्मान आकाशमिव केवलं नाभिर्नभोगनिर्मुखमम्बुरेतो द्यौः शीर्षमासा श्रुतिरङ्घ्रिरुर्वी चन्द्रो मनो यस्य दृगर्कात्मा अहं समुद्रो जठरं भुजेन्द्रः रोमाणि यस्यौषधयोऽम्बुवाहाः केशा विरिञ्चोधिषणा विसर्गः प्रजापतिर्हृदयं यस्य धर्मः स वै भवान् पुरुषो लोककल्पः तवावतारोऽयमकुण्ठधामन् धर्मस्य गुप्त्यै जगतो भवाय वयं च सर्वे भवतानुभाविता विभावयामो भुवनानि सप्त त्वमेक आद्यः पुरुषो द्वितीयस्तुर्यः स्वदृग्हेतुरहेतुरीशः प्रतीयसेथापि यथा विकारं स्वमायया सर्वगुणप्रसिद्ध्यै यथैव सूर्यः पिहितश्छायया स्वया छायां च रूपाणि च सञ्चकास्ति एवं गुणेनापिहितो गुणान्स्त्व
मात्मप्रदीपो गुणिनश्च भूमन् यन्मायामोहितधियः पुत्रदारगृहादिषु उन्मज्जन्ति निमज्जन्ति प्रसक्ता वृजिनार्णवे देवदत्तमिमं लब्ध्वा निर्लोकमजितेन्द्रियः यो नाद्रियेत त्वत्पादौ सशोच्यो ह्यात्मवञ्चकः यस्त्वां विसृजते मर्त्य आत्मानं प्रियमीश्वरम् विपर्ययेन्द्रियार्थार्थं विषमत्यमृतं त्यजन् अहं ब्रह्माथ विबुधा मुनयश्चामलाशयाः सर्वात्मना प्रपन्नास्त्वा मात्मानं प्रेष्ठमीश्वरं तं त्वा जगत्स्थित्युदयान्तहेतुं समं प्रशान्तं सुहृदात्मदैवम् अनन्यमेकं जगदात्मकेतं भवापवर्गाय भजामदेवम् अयं ममेष्टो दयितोऽनुवर्ती मया भयं दत्तममुष्यदेव सम्पाद्यतां तद्भवतः प्रसादो यथा हि ते दैत्यपतौ प्रसादः। श्रीभगवानुवाच यदाथ भगवन्स्त्वं नः करवाम प्रियं तव भवतो यद्व्यवसितं तन्मे साध्वनुमोदितम् अवध्योऽयं ममाप्येष वैरोचनिसुतोऽसुरः प्रह्लादाय वरो दत्तो न वध्यो मे तवान्वयः दर्पोपशमनायास्य प्रवृक्णा बाहवो मया सूदितं च बलं भूरि यच्च भारायितं भुवः चत्वारोऽस्य भुजाः शिष्टा भविष्यन्त्यजरामराः पार्षदमुख्यो भवतो न कुतश्चिद्भयोऽसुरः इति लब्ध्वा भयं कृष्णं प्रणम्य शिरसा असुरः प्राद्युम्निं रथमारोप्य सबद्ध्वा समुपानयत् अक्षौहिण्या परिवृतं सुवासः समलङ्कृतं सपत्नीकं पुरस्कृत्य ययौ रुद्रानुमोदितः स्वराजधानीं समलङ्कृतां ध्वजैः सतोरणैरुक्षितमार्गचत्वरां विवेशशङ्खानकदुन्दुभिस्वनैरभ्युद्यतः पौरसुहृद्विजातिभिः य एवं कृष्णविजयं शङ्करेण च संयुगं संस्मरेत् प्रातरुत्थाय न तस्य स्यात् पराजयः। श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां दशमस्कन्धे उत्तरार्धे अनिरुद्धानयनं नाम 63तमोऽध्यायः।